संकल्पप्रभवान् कामान् संकल्पप्रभवान् कामान् संकल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः त्यक्त्वा सर्वान् शेषतः त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं मनसैवेन्द्रियग्रामं विनियम्य समन्ततः संकल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः संकल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः संकल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः संकल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः संकल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः संकल्पप्रभवान् कामान् त्यक्त्वा सर्वान् शेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः।